सदृष्टो मृडयाति नः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमञ्च धन्वनस्त्वमुपयोरात्मीयोज्याम् याश्च ते हस्त इषवः पराता भगवो वपा अवदत्यदनुस्त्वगुं सहस्राक्षशतेषु ते निशीर्यशल्यानां मुखा शिवो नः सुमना भवा विज्यं धनुः कपर्दिनो विशल्यो बाणवागुम् उता अनेशन्नस्येषव आहुरस्य निषङ्गतिः याते हेतिर्मेणुष्टमहस्ते बभूव ते धनुः तयास्मात् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायाना तताय तृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव तन्वने परिते तन्वनो हेतिरस्मान् प्रणक्त विश्वतः